अथ चराचरलयस्थलम् लिङ्गैक्ये तु समापन्ने लिङ्गैक्येतु समापन्ने चरणाचरणे गते चरणाचरणे गते निर्देहि स भवेद्योगी निर्देहि स भवेद्योगी चराचरविनाशकः विनाशकः चराचर विनाशकः प्रतीतिर्जगतामियम् प्रतीतिर्जगतामियम् स्वात्मैकबोधात्तनाशे स्वात्मैकबोधात्तनाशे कुतो विश्वप्रकाशनम् कुतो विश्वप्रकाशनम् यथा मेघा समुद्भूता यथा मे गा समुद्भूताः विलीयन्ते नभस्थले विलीयन्ते नभस्थले तथात्मनि विलीयन्ते तथात्मनि विलीयन्ते विषयास्वानुभाविनः विषयास्वानुभाविनः स्वप्ने दृष्टं यथावस्तु स्वप्ने दृष्टं यथावस्तु वस्तु प्रभो प्रबोधे लयमश्नुते तथा सांसारिकं सर्वं तथा सांसारिकं सर्वम् आत्मज्ञाने विनश्यति आत्मज्ञाने विनश्यति जाग्रत्स्वप्न सुप्षु भ्यः जाग्रत्स्वप्नसुषुप्तिभ्यः परावस्थामुपेयुषः परावस्थामुपेयुषः परावस्थामु किं वा प्रमाणं किं ज्ञेयम् किं वा प्रमाणम् किम् ज्ञेयम् किं वा ज्ञानस्य साधनम् किं वा ज्ञानस्य साधनम् तुर्यातीतपदम् यत् तुर्यातीतपदम् यत् तत् दूरम् वाङ्मनसाध्व अनुप्रविश्य तद्योगी अनुप्रविश्य तद्योगी न भूयो विश्वमीक्षते न भूयो विश्वमीक्षते नान्यत् पश्यति योगीन्द्र नान्यत् पश्यति योगीन्द्रो नान्यज्ञानाति किञ्चन नान्यजानाति किञ्चन नान्यच्छृणोति सन्दृष्टे नान्यच्छृणोति सन्दृष्टे चिदानन्दमये शिवे शिदानन्दमये शिवे असदेव जगत् सर्वम् असदेव जगत् सर्वम् सदिव प्रतिभासते सदिव प्रतिभा सदे नाते शिवे तदज्ञानम् ज्ञाते शिवे तदज्ञानम् स्वरूपमुपपद्यते स्वरूपमुपपद्यते इति चराचरलयस्थलम्